श्रीनारायणाष्टोत्तरशतनाम स्तोत्रम्। श्रीगणेशाय नमः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय सतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजा पतये नमस्ते। नारायणाय रविकोटिसमाम्बराय। नारायणाय च हराय मनोहराय। नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोटनाय। नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छिताय नारायणाय कुशलाय धुरन्धराय। नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय। नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय। नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रीः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनगमनं तमालवर्णं रविगर्गौरवराम्बरं दधाने वपुरलकुलावृतान्ननाब्जं विजयसखे रतिरस्तु मे नवद्य। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनैकजन्मकृतपापचयात् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ति। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितम्। तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशम्। श्रीवत्साङ्कश्च सर्वेषा अङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनम्। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्मा विष्णुमहेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मा गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलेपति। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः सर्वं विष्णुमयं जगत्। तुलस्योवाच। ॐ नमो भगवते तुभ्यं नारायण जगत्पते। केवलानुभवानन्द स्वरूप परमेश्वर। कंसारये महेशाय केशवाय नमोऽस्तु ते। हरये नरसिंहाय श्रीकान्ताय नमो नमः। नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः। नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः। नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः। नमो नीलघनश्याम तनवे धृतमूर्तये। बहुरूपोरुरूपाय निरूपाय नमो नमः। पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो। अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च। तवैवाहं सुखकरा त्वञ्च मे प्रभुरीश्वर। नमस्तुभ्यं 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 हरे नमः। इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणम्। पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं पद्मपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं। वामाङ्कारूढसेता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुर्जटा मण्डलं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटे प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं। रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासे तूर्णधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्तातु माविर्भूतमजं विभो। रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्रप्रियः सुते घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु खरध्वंसे नाभिं जामवदाश्रयः। सुग्रीवेशः कटे पातु सक्थिनी हनुमत्प्रभुः ऊरू रघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणास्येदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृते पठेत् स चिरायुः सुखी पुत्रे विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो राम कवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभो। तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमौ। आतसज्जधनुषा विशुस्पृशा वक्षया शुगनिषङ्गषङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गे चापबाणधरो युवा गच्छन् मनोरथान्नश्च रामः पातु स लक्ष्मणः। रामो दाशरथे शूरो लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेय पराक्रमः। इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि, श्रीरामचन्द्रचरणौ वचसा प्रणमामि, श्रीरामचन्द्रचरणौ शिरसा नमामि, श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः, स्वामी रामो मत्सखा रामचन्द्रः, सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा, पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दन। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। हर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे, हो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजा पतये नमस्ते। नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते। नारायणाय सुरथाय सुहृत्सिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रीपतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमनं तमालवर्णं रविगर्गौरवराम्बरं दधाने वपुर्लकुलावृतान्ननाब्जं विजयसखे रतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयात् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ति। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजो महावीर्यं सर्वशत्रुनिकृन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मणोदितम् तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणाम्। पादौ रक्षतु गोविन्दो जङ्घे चैव त्रिविक्रमः। ऊरू मे केशवः पातु कटिं चैव जनार्दनः। नाभिं चैवाच्युतः पातु गुह्यं चैव तु वामनः। उदरं पद्मनाभश्च पृष्ठं चैव तु माधवः। वामपार्श्वं तथा विष्णुर्दक्षिणं मधुसूदनः। बाहू वै वासुदेवश्च हृदि दामोदरस्तथा। कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलम्। माधवः कर्णमूले तु हृषीकेशश्च नासिके। नेत्रे नारायणो रक्षेत् ललाटं गरुडध्वजः। कपोलौ केशवो रक्षेत् वैकुण्ठः सर्वतो दिशम्। श्रीवत्साङ्कश्च सर्वेषा अङ्गानां रक्षको भवेत्। पूर्वस्यां पुण्डरीकाक्ष आग्नेयां श्रीधरस्तथा। दक्षिणे नारसिंहश्च नैऋत्यां माधवोऽवतु। पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः। गदाधरस्तु कौबेर्या मीशान्यां पातु केशवः। आकाशे च गदा पातु पाताले च सुदर्शनम्। सन्नद्धः सर्वगात्रेषु प्रविष्टो विष्णुपञ्जरः। विष्णुपञ्जरविष्टोऽहं विचरामि महीतले। राजद्वारे पथे घोरे सङ्ग्रामे शत्रुसङ्कटे। नदीषु च रणे चैव चोरव्याघ्रभयेषु च। डाकिनी प्रेतभूतेषु भयं तस्य न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर। रक्षन्तु देवताः सर्वा ब्रह्मा विष्णुमहेश्वरः। जले रक्षतु वाराह स्थले रक्षतु वामनः। अटव्यां नारसिंहश्च सर्वतः पातु केशवः। दिवा रक्षतु मां सूर्यो रात्रौ रक्षतु चन्द्रमः। पन्थानां दुर्गमं रक्षेत् सर्वमेव जनार्दनः। रोगविघ्नहतश्चैव ब्रह्मः गुरुतल्पगः। स्त्रीहन्ता बालघाती च सुरापो वृषलेपति। मुच्यते सर्वपापेभ्यो यः पठेन्नात्र संशयः। अपुत्रो लभते पुत्रं धनार्थी लभते धनं। विद्यार्थी लभते विद्यां मोक्षार्थी लभते गतिम्। आपदो हरते नित्यं विष्णुस्तोत्रार्थसम्पदा। यस्त्विदं पठते स्तोत्रं विष्णुपञ्जरमुत्तमम्। मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। गोसहस्रफलं तस्य वाजपेयशतस्य च। अश्वमेधसहस्रस्य फलं प्राप्नोति मानवः। सर्वकामं लभेदस्य पठनान्नात्र संशयः। जले विष्णुः स्थले विष्णुर्विष्णुः पर्वतमस्तके। ज्वालामालाकुले विष्णुः। सर्वं विष्णुमयं जगत्। तुलस्योवाच। ॐ नमो भगवते तुभ्यं नारायण जगत्पते केवलानुभवानन्द स्वरूप परमेश्वर। कंसारये महेशाय केशवाय नमोऽस्तु ते। हरये नरसिंहाय श्रीकान्ताय नमो नमः। नमो भक्त्यैकलभ्याय तर्कदूराय ते नमः। नमो वेदान्तवेद्याय विद्यावेद्याय ते नमः। नमस्ते श्रुतिगम्याय श्रुतिस्तुत्याय ते नमः। नमो नीलघनश्याम तनवे धृतमूर्तये। बहुरूपोरुरूपाय निरूपाय नमो नमः। पूजकाय च पूज्याय पत्रपुष्पफलः प्रभो। अभवाय भवेच्छेत्रे सुखदुःखप्रदाय च तवैवाहं सुखकरा त्वञ्च मे प्रभुरीश्वर। नमस्तुभ्यं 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 हरे नमः। इति श्रुत्वा दण्डवत्सा कृत्वा तञ्च प्रदक्षिणम् पुनस्तुष्टावतुष्टात्मा वचोभिर्मलः सखी। ध्यानं ध्यायेदाजानुबाहुं धृतसरधनुषं पद्मपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसेता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुर्जटा मण्डलं रामचन्द्रम्। चरितं रघुनाथस्य शतकोटे प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासेतूर्णधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्तातु माविर्भूतमजं विभो। रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः। कौसल्येयो दृशो पातु विश्वामित्र प्रियः सुते घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु खरध्वंसे नाभिं जामवदाश्रयः। सुग्रीवेशः कटे पातु शक्तिनी हनुमत्प्रभो ऊरू रघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत पातु जङ्घे दशमुखान्तकः पादौ विभीषणास्येदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृते पठेत् स चिरायुः सुखी पुत्रे विजयी विनयी भवेत्। पातालभूतलव्योम चारिणच्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो राम कवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां। विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभो। तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमौ। आतसज्जधनुषा विशुस्पृशा वक्षया शुगनिषङ्गषङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम्। सन्नद्धा कवची खड्गे चापबाणधरो युवा गच्छन् मनोरथान्नश्च रामः पातु स लक्ष्मणः। रामो दाशरथे शूरो लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेय पराक्रमः। इत्येतानि जपन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्न ते संसारिणो नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायः पतये नमः। श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दन। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। हर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जन। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।